द्वितीयस्कन्धः अतः प्रथमोऽध्यायः फ्रम् श्लोक 36 अपिस्पदोर्भ्यां विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोदप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृतागेष्वगमत्यमर्षि किं वा कृतागेष्वगमत्यमर्षीं किं वा कृतागेष्वगमत्यमर्षीं भीमो हि वद्दीर्घतमं व्यमुञ्चत् दीर्घो इव दीर्घतमं व्यमुञ्चत् भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपातं रणभूर्णसेः यस्याङ्घ्रिपादं रणपूर्णसेः मार्गं गदाया शरतो विचित्रम् मार्गं गदायाश्चरदो विचित्रं किं वा कृतागेष्वगमत्यमर्षीं भीमो हि वद्दीर्घतमं व्यमुञ्चते यस्याङ्घ्रिपादं रणपूर्णसेः मार्गं गदायश्चरदो विचित्रम् कच्चिद्यशोधारतयूथपाना गाण्डीव दण्डो परतारिहस्ते अलक्षितो यच्छरकूटगूढः मायाकिरातो गिरिशस्तुतोष यमावुतस्त्वित्तनयो पृथायाः यमावुदस्मित्तनयो पृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव पक्ष्मभिरक्षिणीव प्रेमात उद्धाय मृधेश्वरिक्थम् मृदेश्वरिक्तम् परात् सुपर्णाविव वज्रिवक्त्रात् यमावुतस्त्वित्तनयो मायाकिरातो गिरिशस्तुतोष यमावुतस्त्वित्तनयो पृथायाः पार्थैर्हृदौ पक्ष्मभिरक्षिणीव प्रेमाद उद्धाय मृदेश्वरिक्तौ
परात् सुपर्णाविव वज्रिवक्त्राद् अहो प्रतापि ध्रियतेर्भकार्थे राजर्षिवर्येण विनापि तेन यस्त्वेकवीरोऽधिरतो विजिज्ञे धनुर्द्वितीयः ककुभश्च तस्रः सौम्यानुशोचेतमधः पतन्तम् सौम्यानुशोचे तमदः पदन्तौ सौम्यानुशोचे तमदः पदन्तौ रात्रे परेताय विदुद्रुगेयः रात्रे परेताय विदुतृगेयः रात्रे परेताय विदुतृगेयः निर्यापितो येन सुहृत्स्वपुर्या निर्यापितो येन सुकृत्स्वपुर्या निर्यापितो येन सुकृत्स्पुर्या सुहृत्स्वपुर्या सुकृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन अगं स्वपुत्रान् समनुव्रतेन सौम्यानुशोचे तमदः पदन्तौ रात्रे परेताय विदुतृगेयः निर्यापितो येन सुकृत्स्वपुर्या अगं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्यविडम्बनेन कृशो नृणां चालयतो विधातुः नान्योपलक्ष्य पदवीं प्रसादात् चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिपदोत्पथानाम् नूनं नृपाणां त्रिमदोत्पदानां महीमुहुश्चालयतां च मूभिः मगिमुगुश्चालयतां च मूभिः वदात् प्रपन्नार्तिजिहीर्षयेषोऽपि वदात् प्रपन्नाति येषोभिः यशोऽपि वदात् प्रपन्नार्तिजिहीर्षयेषोऽपि वदात् प्रपन्नाति जिगीषयोऽपि वदात् जिगीषयेषोऽपि वदात् प्रपन्नाति जिगीषयेषोऽपि अपैक्षताघं भगवान् कुरूणाम् अपेक्षदागं भगवान् कुरूणां नूनं नृपाणां त्रिमदोत्पदानां
मगिं मुगुश्चालयदां च भूभिः वदात् प्रपन्नाति जिगीर्ष येषोभिः उपेक्षदागं भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय अजस्य जन्मोत्पतनाशनाय अजस्य जन्मोत्पतनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसाम् सर्वाण्यकर्तव्यग्रहणाय पुंसाम् सर्वाण्यकर्तव्यग्रहणाय पुंसाम् नन्वन्यता कोऽर्हति देहयोगम् अन्वन्यता कोऽर्हति देहयोगम् अन्वन्यता कोऽर्हति देहयोगम् परो गुणानामुत कर्मतन्त्रम् परागुणानामुदकर्मतन्त्रम् परागुणानामुदकर्मतन्त्रम् अजस्य जन्मोत्पतनाशनाय कर्माण्यकर्तव्यग्रहणाय पुंसाम् अन्वन्यता कोऽर्हति देहयोगम् परागुणानामुदकर्मतन्त्रम् तस्य प्रपन्नाखिल लोकपानाम् तस्य प्रपन्ना किल लोकपानाम् अवस्थितानाम् अनुशासने स्वे अवस्थितानाम् अनुशासने स्वे अर्थाय जातस्य यदुष्पजस्य अर्थाय जातस्य वार्तां सखे कीर्तयतीर्थकीर्तेः वार्तां सखे कीर्तयतीर्थकीर्तेः तस्य प्रपन्ना किल लोकपानाम् अवस्थितानामनुशासने स्वे अर्थाय जातस्य यदुष्पजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः इति श्रीभागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे प्रथमोऽध्यायः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविंद गोविंद। प्रेमिकेर्न सद्गुरुनाथ महाराज की जय।